दक्षिणाम्नाय शृङ्गेरी शारदा पीठेन प्रवर्त्यमाने अस्मिन् वेदवेदान्तगुरुकुल महाविद्यालये बहवः विद्यार्थिनः स्वीय वेदशाखाः अधीत्य देशे बहुत्र लब्धप्रतिष्ठाः सन्ति। वेदशास्त्राणां प्रचारेण अस्य लोकस्य विशेषतः श्रेयः भवति इत्यत्र नास्ति संशयः। सर्वेषामपि श्रेयः धर्मेण भवति। धर्मश्च अस्य प्रपञ्चस्य आधारभूतः वर्तते। अयञ्च धर्मः वेदेषु तदनुसारि शास्त्रेषु च प्रतिपादितः वर्तते। अतः इदं वेदशास्त्राध्ययनम् अत्यन्तम् आवश्यकं। तदर्थं पाठशालादिव्यवस्था अत्यन्तम् आवश्यकी। तदर्थमेव विशेषतः अत्र वेदवेदान्तगुरुकुलमहाविद्यालयः पूर्वं समारब्धः। अधुना अनेन दक्षिणाम्नाय शृङ्गेरी शारदा पीठेन प्रचाल्यमानः विराजते। अस्मिन् कार्ये विशेषतः ये सनातनधर्म अवलम्बिनः श्रद्धाळवः जनाः सन्ति तेषां सहकारः अत्यन्तम् आवश्यकः भवति। पवित्रेऽस्मिन् कार्ये सर्वेपि आस्तिकाः भागिनः भूत्वा भगवतः वेदपुरुषस्य श्री शारदाचन्द्रमौळीश्वरयोः अस्मद्गुरुचरणानां च परमानुग्रहेण भूयांसि श्रेयांसि प्राप्नुवन्तु इति आशास्महे।